श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं चतुस्त्रिंशः सर्गः सीतान्वेषण वैमुख्याज्ञता कृतज्ञता दोषोऽपि त्वं जागृहि न वालिनमनुसरेति लक्ष्मणः सुग्रीवं तर्जयते। तम प्रतिहतं क्रुद्धं प्रविष्टं पुरुषशभं सुग्रीवो लक्ष्मणं दृष्ट्वा बभूव व्यतितेन्द्रियः क्रुद्धं निःश्वसमानं तं प्रदीप्तमिव तेजसा भ्रातुर्व्यसनसन्तप्तं दृष्ट्वा दशरथात्मजम् उत्पपात हरिश्रेष्ठो हित्वा सौवर्णमासनं महान् महेन्द्रस्य यथा स्वलङ्कृत इव ध्वजः उत्पतन्तमनु अनुत्पेतु समाप्रभृतयः स्त्रियः सुग्रीवं गगने पूर्णं चन्द्रं तारागणा इव संरक्तनयन श्रीमान् सञ्चचार कृताञ्जलिः बभूवावस्थितस्तत्र कल्पवृक्षो महानिव द्वितीयं सुग्रीवं नारी मध्यगतं स्थितम् अब्रवी लक्ष्मण क्रुद्धः सतारं शशिनं यथा सत्वाभि जनसंपन्नः सानुक्रोशो जितेन्द्रियः कृतज्ञ सत्यवादी च राजा लोके महीयते यस्तु राजा स्थितो धर्मे मित्राणामुपकारिणां मिथ्या प्रतिज्ञां कुरुते को नृशंसतस्ततः शतमश्वानृते हन्ति सहस्रं तु गवानृते आत्मानं स्वजनं हन्ति पुरुषः पुरुषानृते पूर्वं कृतातो मित्राणां न तत् प्रतिकरोति यः कृतज्ञः सर्वभूतानां सवद्य प्लवगेश्वरः प्लवगेश्वर गीतोऽयं ब्रह्मणा श्लोकः सर्वलोक नमस्कृतः दृष्ट्वा कृतज्ञं क्रुद्धेन तन्निबोध प्लवङ्गम गोग्ने चैव सुरापे च चोरै भग्नवते तथा निष्कृति विहिता सद्भिः कृतज्ञे नास्ति निष्कृतिः अनार्यस्त्वं कृतज्ञश्च मिथ्यावादी च वानर पूर्वं कृतार्थो रामस्य न तत्प्रतिकरोषि यत् ननु नाम कृतार्थेन त्वया रामस्य वानर सीताया मार्गणे यत्नः कर्तव्य कृतमिच्छता सत्वं ग्राम्येषु भोगेषु सक्तो मिथ्या प्रतिश्रवः न त्वां रामो विजानीते सर्पं मण्डूकराविनं महाभागेन रामेण पापकरुणविदेन करुणवेदिना हरिणां प्रापितो राज्यं त्वं दुरात्मा महात्मना कृतं चेन्नातिजानीषे राघवस्य महात्मनः सद्यस्त्वं निशितैर्बाणैर् हतो द्रक्ष्यसि वालिनं न संकुचित पन्ता येन वाली हतो गतः समये तिष्ठ सुग्रीव मा वाली पतमन्वगा ननूनमिक्ष्वाकु वरस्य कार्मुकान् चरांश चराश्च तान् पश्यसि वज्रसन्निभान् ततः सुखं नाम विषेवसे सुखी न सा रामकार्यं मनसात्यवेक्षसे। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे चतुस्त्रिंशः सर्गः।